श्रीपरमात्मने नमः। गुरुवायुपुराधीशं विष्णुं नारायणं हरिं वासुदेवं जगन्नाथं कृष्णं वन्दे जगद्गुरुं। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम्। శ్రీమన్నారాయణీయము అష్టమ స్కంధ పరిచ్ఛేదము 31వ దశకము బలిదర్పశమనము భవదనుగ్రహ వర్ణనము. ప్రీత్యా దైత్యస్తవతను మహః ప్రేక్షణాత్ సర్వథాపి త్వామారాధ్యన్నజితరచయన్నంజలిం సంజగాద మత్తః కింతే సమభిలషితం విప్రసూనో వదత్వం वित्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमनादैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासिथ त्वम् सर्वं देहीति तु निगदिते कस्य हास्यं न वा स्यात् विश्वेशं मां त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुनेत्यालपत्त्वां सदृप्यन् यस्माद्दर्पात् त्रिपदपरिपूर्त्यक्षमः क्षेपवादान् बन्धं चासा वगमदतदर्होऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामेऽथतोऽयं दैत्याचार्य स्तव खलु परीक्षार्थिनः प्रेरणात् तं मामादेयं हरिरयमिति व्यक्तमेवा बभाषे याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशप्तोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि सप्रार्पयत्तोयपूर्वं निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुर्ऋषयः सामराः पुष्पवर्षं दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृधदवधीकृत्य विश्वाण्डभाण्डं त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डीतोयै रसिचदपुनाद्यज्जलं विश्वलोकान् हर्षोत्कर्षात् सुबहुननृते खेचरैरुत्सवेऽस्मिन् भेरीं निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्राग्जिताः स्मः किं वो युद्धैरिति बलिगिरा तेऽथ पाताळमापुः पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः तार्तीयीकं दिश मम पदं किं न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवित्वां दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिन्तं विप्रैः सन्ता नितमखवरः पाहि वातालयेश
श्रीहरये नमः।